ನಂತರ ವರಮಹಾಲಕ್ಷ್ಮಿ ಹಬ್ಬದ ವಿಶೇಷ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಮತ್ತೊಮ್ಮೆ ಸ್ವಾಗತ ನಮ್ಮ ಜೊತೆ ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಗೊತ್ತಿರೋ ಹಾಗೆ ಬ್ರಹ್ಮಶ್ರೀ ಡಾಕ್ಟರ್ ಭಾನುಪ್ರಕಾಶ್ ಶರ್ಮ ಗುರುಗಳು ಗುರುಗಳು ಹೇಗೆ ವ್ರತವನ್ನ ಮಾಡಬೇಕು ಅನ್ನೋದ್ರ ಬಗ್ಗೆ ತಿಳಿಸ್ಕೊಡ್ತಾ ಇದ್ರು ಇನ್ನಷ್ಟು ಅವರಿಂದ ತಿಳ್ಕೊಳ ಬನ್ನಿ ಗುರುಗಳೇ ವ್ರತ ಇನ್ನಷ್ಟು ತಿಳಿಸ್ಕೊಂಡಿದ್ವಿ ಈಗ ದೇವಿಯನ್ನ ಅಭಿಷೇಕವನ್ನು ಮಾಡಿದ್ವಿ ಮಂಟಪದಲ್ಲಿ ಅಲಂಕಾರ ಸೀರೆಗಳನ್ನು ವಸ್ತ್ರ ಆಭರಣದ ಅಲಂಕಾರವನ್ನು ಮಾಡಿ ರೆಡಿ ಮಾಡಿದ್ವಿ ಎಲ್ಲ ಪ್ರಾಣವಾಗಿ ದೇವಿಯನ್ನ ಅಂಗಪೂಜೆ ಅಂತ ಕರೀತಾರೆ ಅಂದರೆ ತಲೆಯಿಂದ ಕಾಲೋರಿಗೆ ದೇವಿಯನ್ನು ಎಲ್ಲ ಕಡೆ ಧ್ಯಾನ ಮಾಡುತ್ತಾ ಪಾದದಿಂದ ಪೂಜೆ ಶುರು ಮಾಡಬೇಕು ಪಾದ ಕೈಗಳು ಕಂಕಣಗಳು ಭಾವನೆ ನಮ್ಮಲ್ಲಿ ಆ ದೇವಿಯಲ್ಲಿ ಬಂದು ತಕ್ಷಣ ಯದ್ಭಾವಂ ತದ್ಭವತಿ ಅಂತ ಹೇಳಿದರೆ ಆ ಥರ ಅಂಗಪೂಜೆ ಹೇಳ್ತಾ ಇರ್ತೀನಿ ನೀವೆಲ್ಲರೂ ಸೀತಾ ಮಂತ್ರಾಕ್ಷರದಿಂದ ಕಲಶದಲ್ಲಿ ದೇವಿಯನ್ನು ಪೂಜೆ ಮಾಡ್ತಾರೆ ಓಂ ರಮಾ ನಮಃ ಪಾದೋ ಪೂಜ ಜಹಾಮೀ ಕ್ಷೀರಾಧಿತನ ನಮಃ ಗುಲ್ಪೋ ಪೂಜ ಜಾಮಿ ನಮಃ जाननी पूजयामि ॐ कमलायै नमः जङ्गे पूजयामि ॐ सर्वसम्पत्प्रदायिन्यै नमः ऊरुं पूजयामि ॐ इन्दिरायै नमः कठिं पूजयामि ॐ विष्णुवल्लभायै नमः नाभिं पूजयामि ॐ कमलवासिन्यै नमः कुक्षिं पूजयामि ॐ सर्वदायिन्यै नमः उदरं पूजयामि ॐ हरिप्रियायै नमः हृदयं पूजयामि ॐ मङ्गलदेवताय नमः वक्षस्थलं पूजयामि ॐ श्रीजय नमः स्तनो पूजयामि ॐ लोकमात्रे नमः बाहुं पूजयामि ॐ कमलहस्तायै नमः हस्तान् पूजयामि परप्रदः नमः भुजो पूजयामि ॐ लोकजनन्यै नमः ओ नेत्राणि पूजयामि ॐ प्रसन्नवदनहयै नमः उदजं पूजयामि ॐ इन्दिरायै नमः ललाटं पूजयामि ॐ क्षीरसागरकन्यकायै नमः शिरः पूजयामि ॐ श्रीवरमहालक्ष्मी नमः अङ्गपूजां समर्पयामि दूरग्रन्थिदेवताभ्यो नमः हरिद्राकुङ्कुमं समर्पयामि अक्षतां समर्पयामि पुष्पाणि समर्पयामि दोरग्रन्थिदेवताभ्यो नमः ॐ रमायै नमः ॐ प्रथमग्रन्थिं पूजयामि ॐ सर्वमङ्गलायै नमः द्वितीयग्रन्थिं पूजयामि मन्मथवासिन्यै नमः चतुर्थग्रन्थिं पूजयामि विष्णुवल्लभायै नमः चतुर्थग्रं पञ्चमग्रन्थिं पूजयामि क्षीराब्धिकन्यकायै नमः षष्टग्रन्थं पूजयामि ओं लोकमात्रेय नम समग्रंथि पूजयामी ओं भागवजी नम अष्टमग्रंथि पूजयामी ओं पद्मस्ताजय नम नवमग्रंथि पूजयामी पुष्पाजय नम दशमग्रंथि पूजयामी ओं तुष्टि नम एकादश्रंथि पूजयामी वरलक्ष्मी नम द्वादश्रंथि पूजयामी श्रीवरमाल्मी नम ग्रंथिपूजा तमर्पयामी ॐ रमायै नमः पुष्पं दमर्पयामि इन्दिरायै नमः पूगपुष्पं दमर्पयामि पद्मप्रियायै नमः पुन्नागपुष्पं दमर्पयामि हरिप्रियायै नमः वकुलपुष्पं दमर्पयामि ॐ लोकमहात्रे नमः मल्लिकापुष्पं दमर्पयामि कमलवासिन्यै नमः सेवन्तिकापुष्पं दमर्पयामि पद्मनिलजः यै नमः पद्मपुष्पं दमर्पयामि श्रीवरमहालक्ष्मी नमः महा, नीलोत्पलपुष्पं दमर्पयामि सर्वैश्वर्यकारिण्यै नमः ॐ नानाभिधपरिमलपत्रपुष्पाणि दमर्पयामि इदपत्रपूजे ॐ महादेव्यै नमः महालक्ष्मी नमः महा, वाचीपत्रं दमर्पयामि पद्माजै नमः मर्गपत्रं दमर्पयामि शैवशङ्कर्यै नमः सेवन्तिकापत्रं दमर्पयामि शिवप्रदायै नमः हिरिवन्तिकापत्रं दमर्पयामि तपरसुन्दर्ये नमः बिल्लपत्रं दमर्पयामि इष्टप्रजायै नमः इष्टक्रान्तपत्रं दवर्पयामि महादेव्ये नमः श्रीवरमहालक्ष्मे नमः पत्रपूजां दवर्पयामि अथ आभरणपूजां करिष्ये ॐ महालक्ष्मी नमः ॐ पद्मायै नमः ॐ कपलवासिन्यै नमः महादेव्यै नमः ॐ प्रथमाभरणपूजां दवर्पयामि द्वितीयाभरणपूजां गरिष्ये नमः वृषभाजी नमः नमः कर्कटाजी नमः सिंहाजी नमः कन्याजीनमः नमः वृश्चिकाजी नमः नमः धनुषे नमः मकराय नमः कुम्भाय नमः नमः ॐ द्वितीयाभर्णपूजां दवर्पयामि श्रीपरमहालक्ष्मी नमः नानाभिधपरिमळवस्त्रपुष्पपूजां दवर्पयामि ఇక మహాలక్ష్మి అష్టోత్తర హతీ మనస్సే ధ్యాన మాట్లా సహిత ఆ కుంకుమార్చన పూజ మహాలక్ష్మికి ఓం శ్రీ శ్రీవరమహాలక్ష్మై నమ ఓం ప్రకృత్యై నమ ఓం వికృత్యై నమ విద్యాజయ నమ ఓం సర్వభూతప్రదాజయ నమ ఓం శ్రద్ధాజయ నమ ఓం సురభ్యై నమ ఓం పరమాత్మకాజయ నమ ఓం పద్మాజయ నమ ఓం వాచై నమ ఓం సురభ్యై నమ పద్మనిలయాజయ నమ శ్రుతజయ నమ स्वाहा जय नम सुधा नम सुधाई नम जय नम ओं हिरण्यय नम ओं लक्ष्मी नम ओं जय नम ओम विभाव नम ओं आदि नम ओं दिख्यम ओम जय नम ओं विभाव नम ओं वसुदाई नम ओं वसुदारण्यय नम ओं कमलाजय नम ओम जय नम ओं काम नम ओं क्रोधसंभवायी नम ओं शुभप्रदाय नम ॐ नृुवेच्चानन्दाय नमः ॐ वरलक्ष्मी नमः ॐ नमः ॐ नन्दाजी नमः महालक्ष्मी नमः वसुप्रदाजय नमः शुभाजी नमः ओम् अरण्यप्राकाराजय नमः ॐ शब्दतलयाजी नमः ओं मङ्गलाजी नमः मङ्गलदेवताजी नमः विष्णुवक्षस्थलस्थिताजी नमः श्रीवरमहालक्ष्मी नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि वीक्षकरे पूजाविधि विधानं मे विरामनन्तरम्